ॐ गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देव महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परन्नास्ति तस्मै श्रीगुरवे नमः। ॐ नमो गणेश विघ्नेश गिरिजानन्दन प्रभुः मम विघ्नविनाशाय गणधिपतये नमः। सरस्वती महामाये विद्ये कमललोचने मम कंठ सदा वासे वाक्यदेवी नमस्तुते। अथ श्रीसूक्तम्। हरिः ॐ। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं बिन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवे श्रीर्मादेवीर्जुषतां कांसस्मितां हिरण्यप्रकारा मद्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजात वनस्पतिस्तव वृक्ष अथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्या लक्ष्मीः उपेतुमान् देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूत अस्मि राष्ट्रे अस्मिन् कीर्तिमृद्धिं ददातु मे ह्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीनाशयाम्यहम् अभूतिम समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकृतिं वचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्ली तव समे गृहे नीच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दस्य स्वान् विन्देयं पुरुषानहं यस्सुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहम् सूक्तं पञ्चदश चञ्च श्रीकामस्य ततं जपम्। हरिः ॐ। हिरण्याभरणां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं बिन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवे श्रीर्मादेवीर्जुषतां कांसस्मितां हिरण्यप्रकाराम् आर्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्य त्वां वृणे। आदित्यवर्णे तपसो अधिजात वनस्पतिस्तव वृक्ष अथ बिल्वः
तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्या अलक्ष्मीः उपेतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूत अस्मि राष्ट्रे अस्मिन् कीर्तिमृदिं ददातु मे ह्युत्पिपासामलं ज्येष्ठम् अलक्ष्मीन्नाशयाम्यहम् अभूतिम समृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकृतिं वचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिकिली तव समे गृहे नीच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावदस्य स्वान् विन्देयं पुरुषानहं यत्सुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदश चञ्च श्रीकामः सततं जपेत्। हरिः ॐ हिरण्याभरणां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवे श्रीमादेवीर्जुषतां कांसोऽस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो अधिजात वनस्पति स्तव वृक्ष अथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्या अलक्ष्मीः उपेतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूत अस्मि राष्ट्रे अस्मिन् कीर्तिमृदिं ददातु मे ह्युत्पिपासामलान् ज्येष्ठाम् अलक्ष्मीन्नाशयाम्यहम् अभूतिम समृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारान् दुरदर्शान् नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकृतिं वचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्ली तव समे गृहे नीच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूयां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्य स्वान् विन्देयं पुरुषानहं यस्सुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदश चञ्च श्रीकामः सततं जपेत्। हरिः ॐ हिरण्याभरणां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवे श्रीर्मादेवीर्जुषतां कांसोऽस्मिता हिरण्यप्रकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारं तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो अधिजात वनस्पतिस्तव वृक्ष अथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्या अलक्ष्मीः उपेतुमान् देवसखः कीर्तिश्च मणिना सह
प्रादुर्भूत अस्मि राष्ट्रे अस्मिन् कीर्तिं हृदिं ददातु मे क्षुत्पिपासामलाञ्जष्टाम् अलक्ष्मीन्नाशयाम्यहम् अभूतिम समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिह पह श्रियं मनसः काममाकृतिं वचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्ली तव समे गृहे नीच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्य स्वान् विन्देयं पुरुषानहं यस्सुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामस्य ततं जपेत् हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्य पूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपाहवे श्रीर्मादेवीर्जुषतां कांसोऽस्मितां हिरण्यप्रकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पह्वे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तान् त्वान् वृणे आदित्यवर्णे तपसो अधिजात वनस्पतिस्तव वृक्ष अथ बिल्बः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्या लक्ष्मीः उपेतुमान् देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूत अस्मि राष्ट्रे अस्मिन् कीर्तिं हृदिं ददातु मे क्षुत्पिपासामलाञ्जष्टाम् अलक्ष्मीन्नाशयाम्यहम् अभूतिम समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिह पह्वे श्रियं मनसः काममाकृतिं वचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्ली तव समे गृहे नीच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्य स्वान् विन्देयं पुरुषानहं यस्सुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामस्य ततं जपेत् हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्य पूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपाहवे श्रीर्मादेवीर्जुषतां कांसोऽस्मिता हिरण्यप्रकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पह्वे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तान् त्वान् वृणा आदित्यवर्णे तपसो अधिजात वनस्पतिस्तव वृक्ष अथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्या अलक्ष्मीः उपेतुमान् देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूत अस्मि राष्ट्रे अस्मिन् कीर्तिं हृदिं ददातु मे क्षुत्पिपासामलाञ्जष्टाम् अलक्ष्मीन्नाशयाम्यहम् अभूतिम समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिह पह्वे श्रियं
मनसः काममाकृतिं वचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिकिली तव समेगृहे नीच देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आद्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्य स्वान् विन्देयं पुरुषानहं यस्सुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामसततं जपेत्। हरिः ॐ हिरण्याभरणां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहव्य श्रीर्मार्देवीर्जुषतां कांसोऽस्मितां हिरण्यप्रकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो अधिजात वनस्पतिस्तव वृक्ष अथ बिल्बः तस्य फलानि तपसा नुदन्तु मायन्तरायश्च बाह्या अलक्ष्मीः उपेतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूत अस्मि राष्ट्रे अस्मिन् कीर्तिमृद्धिं ददातु मे ह्युत्पिपासामलाञ्जष्टाम् अलक्ष्मीन्नाश्ययाम्यहम् अभूतिम समृद्धिं च सर्वान्निर्णोद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिह पह्वये श्रियं मनसः काममाकृतिं वचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिकिली तव समे गृहे नीच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आद्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्य स्वान् विन्देयं पुरुषानहं यस्सुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामसततं जपेत्। हरिः ॐ हिरण्याभरणां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहव्य श्रीर्मादेवीर्जुषतां कांसोऽस्मितां हिरण्यप्रकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थिता पद्मवर्णां तामिह पह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो अधिजात वनस्पतिस्तव वृक्ष अथ बिल्बः तस्य फलानि तपसा नुदन्तु मायान्तरायश्च बाह्या अलक्ष्मीः उपेतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूत अस्मि राष्ट्रे अस्मिन् कीर्तिमृद्धिं ददातु मे खित्पिपासामलाञ्जष्टाम् अलक्ष्मीन्नाशयाम्यहम् अभूतिम समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिह पह्वये श्रियं मनसः काममाकृतिं वचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिकिली तव समे गृहे नीच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आद्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्य श्वान् विन्देयं पुरुषानहं यस्सुचिप्रयतो भूत्वा जुहूयादाजमन्वहं सुक्तं पञ्चदशर्चं च श्रीकमः सततं जपेत्। हरिः ॐ हिरण्याभरणां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहौये श्रीर्मादेवीर्जुषतां कांसोऽस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहौये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपसो अधिजात वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायन्तरायश्च बाह्या अलक्ष्मीः उपेतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूत अस्मि राष्ट्रे अस्मिन् कृतिमृधिं ददातु मे क्षुत्पिपासामलाञ्जष्टाम् अलक्ष्मीनाशयाम्यहम् अभूतिम समृद्धिं च सर्वाण्यनुद मे गृहात् गन्धद्वारान् दूरदर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहौये श्रियं मनसः काममाकृतिं वाचः सत्यमसि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्ली तव समे गृहे नीच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आद्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्य स्वान् विन्देयं पुरुषानहं यत्सुचिप्रयतो भूत्वा जुहूयादाजमन्वहं सुक्तं पञ्चदशर्चं च श्रीकमः सततं जपेत्। हरिः ॐ हिरण्याभरणां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहौये श्रीर्मादेवीर्जुषतां कांसोऽस्मितां हिरण्यप्रकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहौये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपसो अधिजात वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मयान्तरायश्च बाह्या अलक्ष्मीः उपेतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूत अस्मि राष्ट्रे अस्मिन् कीर्तिमृधिं ददातु मे क्षुत्पिपासामलाञ्जष्टाम् अलक्ष्मीनाशयाम्यहम् अभूतिम समृद्धिं च सर्वाण्यनुद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहौये श्रियं मनसः काममाकृतिं वाचः सत्यमसि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिकिली तव समे गृहे नीच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आद्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्य स्वान् विन्देयं पुरुषानहं यस्सुचिप्रयतो भूत्वा जुहूयादाजमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्।
हरिः ॐ हिरण्याभरणां हरिणीं सुवर्ण रजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अस्य पूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहव्य श्रीर्मार्देवीर्जुषतां कांसोऽस्मितां हिरण्यप्रकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहो श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोकदेवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तान् त्वान् वृणे आदित्यवर्णे तपसो अधिजात वनस्पतिस्तव वृक्ष अथ बिल्बः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्या अलक्ष्मीः उपेतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूत अस्मि राष्ट्रे अस्मिन् कीर्तिमृद्धिं ददातु मे ख्युत्पिपासामलाञ्ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् अभूतिम समृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहो श्रियं मनसः काममाकृतिं वचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्ली तव समे गृहे नीच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आद्रां यःकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्य स्वान् विन्देयं पुरुषानहं यस्सुचि प्रयतो भूत्वा जुहुयादार्जमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामस्य ततं जपे समर्पण आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी मन्त्रहीन क्रियाहीन भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्ण तदस्तु मे यदक्षरपदभ्रष्टं मातृहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणी नमस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षम्यस्व परमेश्वरी अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मान् कारुण्यभावेन रक्ष रक्ष महेश्वरी रक्ष रक्ष महेश्वरी रक्ष रक्ष महेश्वरी कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि नारायणायेति समर्पयामि नारायणायेति समर्पयामि श्रीगुरुचरणार्पणमस्तु।